ओम नमो मातेश्वरी। माँ दुर्गा का चल रहा है नवरात्र और आज हम लोग करेंगे माता रानी का सप्तलोकी दुर्गा पाठ। ओम नमः शिवाय। शिव जी बोले, हे देवी, तुम भक्तों के लिए सुलभ हो और समस्त कर्मों का विधान करने वाली हो। कलयुग में कामनाओं की सिद्धि हेतु यदि कोई उपाय हो तो उसे अपनी वाणी द्वारा सम्यक रूप से व्यक्त करो। देवी ने कहा, हे देव, आपका मेरे ऊपर बहुत स्नेह है। कलयुग में समस्त कामनाओं को सिद्ध करने वाला जो साधन है वह बतलाऊंगी, सुनो। उसका नाम है अम्बा स्तुति। ओम इस सप्त श्लोकी दुर्गा मंत्र के नारायण ऋषि हैं। अनुष्टुप छंद है। श्री महाकाली, महालक्ष्मी और महासरस्वती देवता हैं। श्री दुर्गा की प्रसन्नता के लिए सप्त श्लोकी दुर्गा पाठ में इसका विनियोग किया जाता है। वे भगवती महामाया देवी ज्ञानियों के भी चित्त को बलपूर्वक खींचकर मोह में डाल देती हैं। माँ दुर्गे, आप स्मरण करने पर सब प्राणियों का भय हर लेती हैं और स्वस्थ पुरुषों द्वारा चिंतन करने पर उन्हें परम कल्याणमयी बुद्धि प्रदान करती हैं। दुख, दरिद्रता, भय हरने वाली देवी, आपके सिवा दूसरी कौन है जिसका चित्त सबका उपकार करने के लिए सदा ही दया से भरा रहता है। नारायण नारायणी, तुम सब प्रकार का मंगल प्रदान करने वाली मंगलमयी हो, कल्याणदायिनी शिवा हो, सब पुरुषार्थों को सिद्ध करने वाली शरणागत वत्सला हो, तीन नेत्रों वाली तुम गौरी हो, तुम्हें नमस्कार। शरण में आए हुए दीनों एवं पीड़ितों की रक्षा करने में संलग्न रहने वाली तथा सबकी पीड़ा दूर करने वाली नारायणी देवी, तुम्हें नमस्कार। सर्वस्वरूपा सर्वेश्वरी तथा सब प्रकार की शक्तियों से संपन्न दिव्य रूपा दुर्गे देवी, सब भयों से हमारी रक्षा करो, तुम्हें नमस्कार है। देवी, तुम प्रसन्न होने पर सब रोगों को नष्ट कर देती हो और कुपित होने पर मनवांछित सभी कामनाओं का नाश कर देती हो। जो लोग तुम्हारी शरण में आ चुके हैं उन पर विपत्ति तो आती ही नहीं। तुम्हारी शरण में गए हुए मनुष्य दूसरों को शरण देने वाले हो जाते हैं। सर्वेश्वरी, तुम इसी प्रकार तीनों लोगों की समस्त बाधाओं को शांत करो और हमारे शत्रुओं का नाश करती रहो। श्री दुर्गा स्तोत्र शतनाम स्तोत्रम। ओम श्री दुर्गाय नमः। शतनाम प्रयक्ष्यामि शृणुष्व कमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती। ओम सती साध्वी भव प्रीता भवानी भवमोचिनी आर्या दुर्गा जया चाद्या त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चंड घंटा महातपा मनोबुद्धि अहंकारा चित्ररूपा चित्ता चिति सर्वमंत्रमयी सत्ता सत्यानंद स्वरूपिणी अनंता भाविनी भाव्या भव्या सदागति। ओम श्री दुर्गाय नमः। शांभवी देव माता च चिंता रत्न प्रिया सदा सर्वविद्या दक्ष कन्या दक्ष यज्ञ विनाशिनी अपर्णा नेकवर्णा च पाटला पाटलावती पटांबर परिधाना कलमंजिर रंजिनी अमेय विक्रम क्रूरा सुंदरी सुरसुंदरी वन दुर्गा च मातंगी मतंग मुनि पूजिता ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुंडा च वाराही लक्ष्मीश्च पुरुषाकृति विमलोत्कर्षणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुल प्रेमा सर्ववाहन वाहना निशुंभ शुंभ हननी महिषासुरमर्दिनी मधुकैटभ च चंडमुंड विनाशिनी सर्वासुर विनाशा च सर्वदानव घातिनी सर्वशास्त्रमयी सत्या सर्वास्त्र धारिणी तथा अनेक शस्त्रहस्ता च अनेक कास्त्रस्य धारिणी कुमारी च कन्या च कैशोरी युति यति अप्रौढ़ा चैव प्रौढ़ा च वृद्ध माता बलप्रदा महोदरी मुक्तकेशी घोर रूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रि तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदूती कराली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं प्रपठेत् नित्यं दुर्गा नाम शताष्टकं न साध्यं विद्यते देवी त्रिषु लोकेषु पार्वती। धनं धान्यं सुतं जायां हयं हस्तिमेव च। चतुर्वर्गं तथा चान्ते लभेन्मुक्ति च शाश्वती। कुमारी पूजयित्वा तु ध्यात्वा देवी सुरेश्वरी पूजयेत् परया भक्त्या पठेन्नाम शताष्टकं तस्य सिद्धिर्भवेत् देवी। सर्वे सुरवरैरपि राजानो दासतां यान्ति राज्यश्रियं वाप्नुयात्। गोरोचना अल्तकुङ्कुमेन सिन्दूरकपूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवेत् सदा धार्यते पुरारी। भौमावस्या निशामग्ने चन्द्रे शतभिषां गते विलिख्यं प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम्। ॐ श्री दुर्गाय नमः। ॐ श्री दुर्गाय नमः। अथ दिव्या कवचम देवी कवच का पाठ। अस्य ॐ अस्य श्री चंडी कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुंडा देवता अंगन्यासोक्त मातरो बीजं दिग्बंध देवतास्तत्त्वं श्री जगदम्बा प्रत्यर्थे सप्तशती पाठांगत्वेन जपे विनियोगः। ॐ नमश्चंडिकाय। ॐ यद् गुह्यं परं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। अस्ति गुह्यतं विप्र सर्वभूतोपकारकं दिव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति च अष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता। उक्तानि नामानि ब्रह्मणेव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चिद् शुभं रणसङ्कटे न पदं तस्य पश्यामि शोकदुःखभयं न हि। यस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान् संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रिगजसमारूढा वैष्णवी गरुडासना माहेश्वरी विषारुणा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी विश्वाहना ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता इतीर्ता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढ़ा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्ति हलं च मुशलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधानित्यं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवी दुष्प्रेक्ष्य शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामेन्द्री अग्न्याम् अग्निदेवता दक्षिणे तु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ईशान्यां शूलधारिणी ऊर्ध्व ब्रह्माणि में रक्षेदस्तात् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुंडा शववाहना। जया में जाग्रतः पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेत् मामूर्ध्नि व्यवस्थिता मालाधारी ललाटे च भ्रोर रक्षेत् यशस्विनी त्रिनेत्रा च भ्रोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुष्धरी नीलग्रीवा वही कंठे नलिकां नलिकोपरि स्कंध्यो खड्गनी रक्षेत् बाहु में वज्रधारिणी हस्त्योर्दण्डिनी रक्षेत् चम्बिका चाङ्गुलीषु च नखाच्छुलेश्वरी रक्षेत् कुक्षो रक्षेत् कुलेश्वरी स्तनो रक्षेन् महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभो च कामी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मृढं गुदे महिषवाहिनी। कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी। जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी। गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसी। पादाङ्गुलीषु श्री रक्षेत् पादास्तलवासिनी। नखान् कराली च कैश्वास ऊर्ध्वकेशिनी। रोमकूपेषु कौबेरी त्वचं बागेश्वरी तथा। रक्तमज्जा वसा मांसान्यस्थिमेदांसि पार्वती। अन्नत्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणि स्थिता। ज्वालामुखी नखज्वालां भेद्यां सर्वसन्धिषु। शुक्रं ब्रह्माणिनि रक्षायां छत्रेश्वरी तथा। अहङ्कारं मनोबुद्धि रक्षेन्मधर्मधारिणी। प्राणापानौ तथा व्यानमुदानं च समानकं। वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना। रसे रूपे च गन्धे च स्पर्शे च योगिनी। सत्त्वं रजस्तमश्चैव रक्षे नारायणी सदा। आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी। यशः कीर्ति च लक्ष्मी च धनं विद्यां च चक्रिणी। गोत्रमिन्द्राणि मे रक्षेन् पशून् मे रक्षतु चण्डिके। पुत्रान् रक्षन् महालक्ष्मी भार्यां रक्षतु भैरवी। पन्थानं सुपथा रक्षेन्मार्गा क्षेमकरी तथा। राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता। रक्षाहीनं तु यत् स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी। पद्मेकं च गच्छेतु यदि इच्छेच्छुभमात्मनः। कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः। यं यं चिन्तन्ते कामं तं तं प्राप्नोति निश्चितम्। परमेश्वर्यतुलं प्रापस्यते भूतले पुमान्। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। त्रिलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्। इदं तु देव्याः कवचं देवानामपि दुर्लभं। यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धान्वितः। दैवी कला भवेत् तस्य त्रिलोक्येष्वपराजिता। जीवेत् वर्षशतं साग्रमृत्युविवर्जिता। नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः। स्थावरं जङ्गमं चैव कृत्रिमं चापि यदृशम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। भूचराः खेचराश्च जलजाश्चोपदेशिका। सहजा कुलजा माला डाकिनी शाकिनी तथा। अन्तरिक्षचरा घोरा डाकिन्यश्च महाबला। ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा। ब्रह्मराक्षसवेताला कुष्माण्डा भैरवादयः। नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते। मानोन्नतिर्भवेद् राज्ञस्तेजो वृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपेत् सप्तशती चण्डी कृत्वा तु कवचं पुरा। यावत् भूमण्डलं धत्ते सशैलवनकाननं। तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी। देहान्ते परमं स्थानं यत् सुरैरपि दुर्लभं। प्राप्नोति पुरुषं नित्यं महामाया प्रसादतः। लभते परं रूपं शिवेन सह मोदते। ॐ श्री दुर्गाय नमः। ॐ श्री दुर्गाय नमः। अथ अर्गलास्तोत्रम्। ॐ अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुऋषि अनुष्टुप् छन्दः श्री महालक्ष्मी देवता श्री जगदम्बा प्रियते सप्तशती पाठाङ्गत्रयं जपे विनियोगः। ॐ नमश्चण्डिकाय। ॐ जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमस्तुते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमस्तुते। मधुकैटभ विद्रावे विविधात्रिवरदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। महिषासुरनरडासि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। रक्तबीजवदे देवी चण्डमुण्ड विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि। अस्तुवद्भ्यो भक्तिपूर्वं तथा त्वां चण्डिके व्याधिनाशिनीं रूपं देहि जयं देहि यशो देहि दिशो जहि। चण्डिके सत्यं ये त्वामचर्यन्ति भक्तितः रूपं देहि जयं देहि यशो देहि दिशो जयि देहि सौभाग्यारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जयि विदेहि दीशितां नाशं विदेहि वल्लमुच्चके रूपं देहि जयं देहि यशो देहि दिशो जयि विदेहि देवी कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि दिशो जयि सुरासुर शिरो रत्न निकृष्ट चरणाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जयि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि दिशो जयि प्रचंड दैत्य दर्पग्नि चंडिके प्रणताय में रूपं देहि जयं देहि यशो देहि दिशो जयि चतुर्भुजे चतुर्वक्त्र संसुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जयि कृष्णेन संस्थे देवी सत्सद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जयि हिमाचल सुतानाथ संसुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जयि इंद्राणी पति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जयि देवी प्रचंड दो दंड दर्प दैत्य दर्प विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जयि देवी भक्त जनोद्याम दत्तानंद दयो अंबिके रूपं देहि जयं देहि यशो देहि दिशो जयि पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणी दुर्ग संसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठे नरः स तु सप्तशती संख्यावरमाप्नोति संपदाम। जो मनुष्य इस स्तोत्र का पाठ करके सप्तशती रूपी महास्तोत्र का पाठ करता है वह सप्तशती की जप संख्या से मिलने वाले श्रेष्ठ फल को प्राप्त होता है, साथ ही वह प्रचुर संपत्ति भी प्राप्त कर लेता है। ओम श्री दुर्गाय नमः। अथ श्री कीलक मंत्र। ओम अस्य श्री कीलक मंत्रस्य शिव ऋषि अनुष्टुप छंद श्री महासरस्वती देवता श्री जगदम्बा प्रत्यर्थ सप्तशती पाठांग जपे विनियोगः। ओम नमश्चंडिकाय। ओम विशुद्ध ज्ञानदेहाय त्रिवेदी दिव्य चक्षुषे श्रेय प्राप्ति निमित्ताय नमः सोमाधारिणे सर्वमेतद्विजानीयान्मन्त्राणां कीलकं सोऽपि क्षेमं वाप्नोति सत्यं जाप्य तत्परं सिद्ध्यन्तो उच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तोत्वां देवी स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो न औषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत् सर्व उच्चाटनादिकं समग्रण्यापि सिद्ध्यति लोकशङ्कामिमां हर कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकार सः समाप्तिर्न च पुण्यस्य तां यथा वह्नि यन्त्रणां सोऽपि क्षेममाप्नोति सर्वमेव न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति थं रूपेण किलेन महादेवेन कीलितं यो निष्किला विधाय नः नित्यं जपति संस्फुटः स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः। न चैवाप्यटतस्तस्य भयं क्वापि जायते न अपमृत्युवशं याति मृतो मोक्षं वाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः। सौभाग्यादि च यत् किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यते भवत्येव समग्रयापि ततः प्रारभ्यमेव ततः। ऐश्वर्यं यत् प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षः स्तुवते सा न किं जने। स्त्रियों में जो कुछ भी सौभाग्य आदि दृष्टिगोचर होता है वह सब देवी के प्रसाद का ही फल है। अतः इस कल्याणमय स्तोत्र का सदा जप करना चाहिए। इस स्तोत्र का मंद स्वर से पाठ करने पर स्वल्प फल की प्राप्ति होती है और उच्च स्वर से पाठ करने पर पूर्ण फल की सिद्धि होती है। अतः उच्च स्वर से ही इसका पाठ करना आरंभ करना चाहिए, जिसके प्रसाद से सर्व ऐश्वर्य, सौभाग्य, आरोग्य, संपत्ति, शत्रुनाश तथा परम मोक्ष की भी सिद्धि होती है। उन कल्याण में जगदम्बा की स्तुति मनुष्य क्यों नहीं करते। ओम श्री दुर्गाय नमः। माता का 32 नाम, जिसे सुनकर के आप शत्रुओं से पीड़ित हों अथवा दुर्भेद्य बंध में पड़े हों, इन 32 नामों के मात्र से संकट से छुटकारा मिल सकता है। इसमें तनिक भी संदेह का स्थान नहीं है। 32 नाम इस प्रकार हैं: दुर्गा दुर्गा त्रिशमनी दुर्गा पद्मनिवारिणी दुर्मक्षिणी दुर्ग साधनी दुर्गनाशिनी दुर्गोद्धारिणी दुर्गनियंत्री दुर्ग महापा दुर्गमा ज्ञानदा दुर्ग दैत्य लोक दवान दुर्गमा दुर्गमा लोका दुर्गमात्म स्वरूपिणी दुर्गमा प्रधा दुर्गम विद्या दुर्गमाश्रिता दुर्गम ज्ञान संस्थाना दुर्गम ध्यान भाषिणी दुर्गमोहा दुर्गमगा दुर्गमार्थ स्वरूपिणी दुर्गमासुर संहंत्री दुर्गमायुद्धारिणी दुर्गमांगी दुर्गमता दुर्गम्या दुर्गमेश्वरी दुर्गभीमा दुर्गभामा दुर्गभा दुर्गदारिणी। नामावली मिमां यस्तु दुर्गाया मम मानवा पठेत सर्वभयान् मुक्तो भविष्यति न संशयः। ओम श्री दुर्गाय नमः। माता का सिद्धि कुंजिका स्तोत्र है, जिसे सुनकर के सभी प्रकार के मंगल को मनुष्य प्राप्त करता है। शिव उवाच शृणु देवी प्रक्ष्यामि कुंजिका स्तोत्रमुत्तमं येन मंत्र प्रभावेण चण्डीजापः शुभो भवेत्। न कवचं न अर्गला स्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनं। कुंजिका पाठ मात्रेण दुर्गा पाठ फलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन स्वयोनिरीव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्धयेत्। कुंजिका स्तोत्रमुत्तमम्। अथ मंत्र। शिव जी कहते हैं कि हे देवी सुनो, मैं उत्तम कुंजिका स्तोत्र का उपदेश करूंगा, जिसके मंत्र के प्रभाव से देवी के जप अर्थात उनके पाठ को सफल किया जा सकता है। कवच अर्गला कीलक रहस्य सूक्त ध्यान न्यास, यहाँ तक कि अर्चन भी आवश्यक नहीं है। केवल कुंजिका के पाठ मात्र से दुर्गा पाठ का फल प्राप्त हो जाता है। यह कुंजिका अत्यंत गुप्त और देवों के लिए भी दुर्लभ है। हे पार्वती, भगवान शिव कहते हैं कि हे पार्वती, इसे स्वयोनि की भांति प्रयत्नपूर्वक गुप्त रखना चाहिए। यह उत्तम कुंजिका स्तोत्र केवल पाठ के द्वारा मारण मोहन वशीकरण स्तंभन और उच्चाटन आदि अभिचारिक उद्देश्यों को सिद्ध करता है। मंत्र है ओम ऐं ह्रीं क्लीं चामुंडाय विच्चे ओम ग्लूं हों क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुंडाय विच्चे ज्वल हं शं लं छं फट् स्वाहा। नमस्ते रुद्ररूपिणी नमस्ते मधुमर्दिनी नमः कैटभारिणी नमस्ते महिषामर्दिनी नमस्ते शुंभहंत्रे च निशुंभासुरघातिनी जागृतं हि महादेवी जपं सिद्धो कुरुष्व मे। ऐं कारी शिशिरूपाय ह्रीं कारी प्रतिपालिका क्लीं कारी कामरूपिण्ये बीजरूपे नमस्ते। चामुंडा चंडघाती च ऐं कारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मंत्ररूपिणी। धाम धीं धूम धूर्जटे पत्नी बाम बीं बूं बागधीश्वरी क्रां क्रीं क्रूं कालिका देवी शां श्रीं शूं मे शुभ कुरु। हों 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 कारूपिण्ये जम जम जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवानी ते नमो नमः। अं कं चं टं तं पं यं शं विं दुं ऐं वीं हं छं धे जाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खें खों खेचरी तथा सां शिं शु सप्तशती देव्या मंत्र सिद्धि कुरुष्व मे। इदं तु कुंजिका स्तोत्रं मंत्र जागते हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। पार्वती यस्तु कुंजिकया देवी हीनां सप्तशती पठेत न तस्य जायते सिद्धिरण्ये रोदनं यथा। भगवान शिव जी कहते हैं कि हे माता, आपको हे रुद्ररूपिणी तुम्हें नमस्कार है। जगत मातेश्वरी आपको नमस्कार है। हे मधुकैटभ दैत्य को मारने वाली तुम्हें नमस्कार है। कैटभ विनाशिनी को नमस्कार है। महिषासुर को मारने वाली देवी तुम्हें नमस्कार है। शत्रु का हनन करने वाली और निशुंभ को मारने वाली तुम्हें नमस्कार है। हे महादेवी, मेरे जप को जागृत और सिद्ध करो। एमकार के रूप में सृष्टि रूपिणी, ह्रीम के रूप में सृष्टि पालन करने वाली, क्लीम के रूप में काम रूपिणी तथा निखिल ब्रह्मांड की बीज रूपिणी देवी तुम्हें नमस्कार है। चामुंडा के रूप में चंड विनाशिनी और अहंकार के रूप में तुम वर देने वाली हो। बिच्चे रूप में तुम नित्य ही अभय देती हो। इस प्रकार ऐं ह्रीं क्लीं चामुंडाय विच्चे इस मंत्र का तुम स्वरूप हो। धाम धीम धूम के रूप में धूर्जटी अर्थात शिव की पत्नी हो। वाम वीं वुम के रूप में तुम वाणी की अधीश्वरी हो। क्राम क्रीम क्रूम के रूप में कालिका देवी और शांग शिंग शिंग के रूप में मेरा कल्याण करो। हुम हुम हुमकार रूपिणी जम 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 बनाधि भ्राम भ्रीम भ्रूम के रूप में हे कल्याणकारी भैरवी भवानी, तुम्हें बार बार प्रणाम करता हूँ। अंग कंग चंग टंग तंग पंग यंग शंग रिंग दुम एम भीम हंग छंग धिजाग्रम धिजाग्रम, इन सबको तोड़ो और दीप्त करो करो स्वाहा। पाम पेम पोम के रूप में तुम पार्वती पुन्ना हो। खांग खेंग खोंग के रूप में तुम खेचरी अर्थात आकाश में विचरण करने वाली अथवा खेचरी मुद्रा हो। सा सी शू स्वरूपिणी सप्तशती देवी के मंत्र के लिए मेरे लिए सिद्ध करो, मंत्र को मेरे लिए सिद्ध करो। यह कुंजिका स्तोत्र मंत्र तुम्हें जगाने के लिए है। इसे भक्तिहीन पुरुष को नहीं देना चाहिए। हे पार्वती, तुम इसे गुप्त रखो। हे देवी, जो बिना कुंजिका के सप्तशती का पाठ करता है उसे उसी प्रकार सिद्धि नहीं मिलती जिस प्रकार वन में रोना निरर्थक होता है। ओम श्री दुर्गाय नमः। अब हम माता के कुछ ऐसे मंत्रों को जानेंगे जिससे सिद्ध संपुट मंत्र कहा गया है और जो किसी विशेष परिस्थिति के लिए रचे गए हैं। विपत्ति नाश के लिए माता का मंत्र है शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणी नमस्तुते। यदि मनुष्य भयभीत हो तो उसे माता को इस मंत्र से पुकारना चाहिए। मंत्र है सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभयस्त्राहिनो देवी दुर्गे देवी नमस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभयस्त्राहिनो देवी दुर्गे देवी नमस्तुते। यदि आरोग्य और सौभाग्य की प्राप्ति के लिए माता का ध्यान करना हो तो इस मंत्र से ध्यान कर सकते हैं। देहि सौभाग्य आरोग्यम देहि में परमम सुखम रूपम देहि जयम देहि यशो देहि दिशो जय। देहि सौभाग्य आरोग्यम देहि में परमम सुखम रूपम देहि जयम देहि यशो देहि दिशो जय। बाधा शांति के लिए माता को इस मंत्र से पुकारेंगे। सर्व बाधा प्रशमनम त्रिलोक्य शाखिलेश्वरी एवमेव त्वया कार्यस्मद्वैरि विनाशिनी। ओम श्री दुर्गाय नमः। ओम श्री दुर्गाय नमः। माता को हम विभिन्न रूपों में देखते हैं और उनसे प्रार्थना करते हैं कि जो इस मंत्र को सुने श्रवण करे उसके सभी त्रिविध तापों का नाश हो। स्वर्ग और मोक्ष की प्राप्ति के लिए माता का अगला मंत्र है सर्वभूता यदा देवी सर्ग मुक्ति प्रदायिनी त्वयं स्थिता अस्तुतै का वा भवन्तु परमोक्तया। स्वर्ग और मुक्ति के लिए सर्वस्य बुद्धिरूपेण जनस्य हृदय संस्थिते सर्गापवर्ग देवी नारायणी नमस्तुते। सब प्रकार के मंगल के लिए माता से प्रार्थना करेंगे। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमस्तुते। शत्रुओं से रक्षा पाने के लिए माता का ध्यान इस मंत्र से करेंगे। सुलेन पाहि नो देवी पाहि खणंगेन चाम्बिके घंटा स्वनेन न पाहि चाप्त जानी जानी स्वनेन च। ओम श्री दुर्गाय नमः। प्रसन्नता प्राप्ति के लिए माता से इस प्रकार प्रार्थना करेंगे। प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रिलोक्यवासिनी निवासी नामिनी लोकानां वरदा भय भाव। ओम श्री दुर्गाय नमः। इस प्रकार से हमने आपको माता के समस्त मंत्रों से परिचय करवाया। आशा है आपको पसंद आए। माता के भक्त।